शिवापराधक्षमापणस्तोत्रं द्वितीयश्लोकः। बाल्ये दुःखातिरेकान्मललुलितवपुः स्तन्यपाने पिपासुः नोऽसक्तश्चेन्द्रियेभ्यो भवमलजनिता जन्तवो मां तुदन्ति नानारोगातिदुःखाद्रुदितपरवशः शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। बाल्ये अहं मलेन लिम्पितेन वपुना अहम् अत्यन्त दुःखितः भवामि। वक्तुं न शक्नोमि। अशुद्धं परितः वर्तते, शुभ्रं कुर्वन्तु इति वक्तुं न शक्नोमि। अतः तस्मिन्नेव अहं भ्रमणं करोमि। पुनः क्षुधा पिपासा अपि भवतः मयि। अतः मातुः स्तन्यपानार्थं प्रतीक्षां करोमि। कदा माता आगच्छति, कदा क्षीरं पाययति इति। एवं मलजनिता इन्द्रियेभ्यः अशक्तः एवं प्रकारेण अहं दुःखं प्राप्नोमि। पुनः मलजनिताः जन्तवः क्रिमिकीटकादयः मां दशनं कुर्वन्ति, मां तुदन्ति। तान् अपसर्तुम् अशक्तः भवामि। मम इन्द्रियेभ्यः अपसारितुम् अशक्तो भवामि। पुनः नानारोगाः कबलिताः भवन्ति मां। नानारोगैः आवृतः अहम् अत्यन्त दुःखात् रुदामि। शरीरं मम वशे नास्ति बाल्यकारणेन। अतः परवशो भवामि। शरीरं परवशो भवति। कदा आगच्छन्ति, कदा मां शुभ्रं कुर्वन्ति, कदा माता स्तन्यपानं ददाति, एवं प्रकारेण अत्यन्त दुःखितो भवामि तस्मिन् समये। अतः शङ्करं स्मर्तुमपि मनः नास्ति। दुःखभरितहृदयेन शङ्करं न स्मरामि। कदापि शङ्करः मयि मनसि भगवन्नामं कदापि न आगच्छति। अतः हे शिव शम्भो, हे महादेव, बाल्ये कृत मम अपराधान् क्षमस्व।
शिवापराधक्षमास्तोत्रं तृतीयश्लोकः। प्रौढोऽहं यौवनस्थो विषयविषधरैः पञ्चभिर्मन्मसन्धौ दष्टो नष्टो विवेकः सुतधनयुवतिस्वादसौख्ये निषण्णः शैवे चिन्ताविहीनं मम हृदयमहो मानगर्वाधिरूढम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। अहं बाल्यात् प्रौढः अस्मि। यौवनस्थः अस्मि। तस्मिन् समये मां विषयान् बाधन्ते। पञ्चेन्द्रियैः कल्पितविषयैः अहं बाधे। पञ्चभिः विषयविषधरैः विषयाः ये वर्तन्ते ते सर्पाः शतशः सहस्रशः सर्पाः इव मां बाधन्ते। पञ्चेन्द्रियैः कल्पितसमानीतविषयः नो चेत् विषयाः मर्मसन्धौ अर्थात् केवलं पञ्चेन्द्रियैः न आनीताः, पञ्चेन्द्रियैः सह मनः अपि वर्तते। मनःषष्ठेन्द्रियाणि इति। षष्ठेन्द्रियः भवति मर्मसन्धिः। तस्मात् आनीताः विषयाः विषधराः सर्पाः इव मां बाधन्ते। तैः सर्पैः अहं दष्टोऽस्मि। पुनः मम विवेकः नष्टः जातः। युवतीनां सुतेषु धनेषु युवतिषु अहम् अत्यन्तम् आस्वादनं कृत्वा सौख्ये अस्मि, सौख्ये निमग्नो भवामि। मम स्वतः मया सम्पादितं मया अर्जितं धनम् एतत् पुनः अस्माकं पत्न्यः, मम पत्नी नो चेत् भर्ता, एवं प्रकारेण अहं तेषु विषयेषु एव अनुरागासक्तचित्तः भवामि। मनः तेषु एव लग्नो भवति। शैवे अर्थात् बाल्यः नाम बालभावः, अज्ञानम् इति। अज्ञाने चिन्ताविहीनः किं
करवाणि किम् अकरवाणि इति धर्माधर्मज्ञानं कर्माकर्मज्ञानं विना एव चरामि। पुनः एवमेव न, मम हृदयं मानगर्वाधिरूढं भवति। धनमदान्धात् अथवा प्रभुत्वेन प्रभुत्वासक्तचित्तः प्रभुत्वे अधिरूढः अधिकारः वर्तन्ते मयि। अतः अत्यन्तम् अभिमानं दुरभिमानं पुनः अत्यन्तगर्वं मयि आवृतः भवति। तस्मिन् विषयेषु आसक्तचित्तः अहं गर्वेण अभिमानेन आवृतचित्तः अहं सुतधनयुवतिषु मग्नचित्तः अहं कदापि त्वां न चिन्तयामि न स्मरामि। अतः भोः शिव, हे महादेव शम्भो, मम अपराधं क्षमस्व। शिवापराधक्षमास्तोत्रं चतुर्थः श्लोकः। वार्धक्ये चेन्द्रियाणां विगलगतिमतश्चाधिदैवादितापैः प्राप्तैरोगैर्वियोगैर्व्यसनकृशतनोर्ज्ञप्तिहीनं च दीनम् मिथ्यामोहाभिलाषैर्भ्रमति मम मनो धूर्जटेर्ध्यानशून्यम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। अहं वार्धक्ये अस्मि। मम शरीरं वृद्धिम् आप्नोति। पुनः इन्द्रियाणां शक्तिः लोपः जातः। मम इन्द्रियाणि एव, किन्तु तैः सह अहं सम्यक् कार्यं कर्तुं न शक्नोमि। अतः विगलितमनः अहं, विगलगतिः अर्थात् सम्यक् चलितुमेव नास्ति, गतिरेव नास्ति। कथं वर्तितव्यं, कथं जीवनं यापितव्यम् इति मम चिन्ता भवति। पुनः आधिदैवादितापैः अहं बाधां प्राप्नोमि। बाधा अनुभूयते मया। आधिदैवादितापैः बाधां प्राप्नोमि अहम्। आध्यात्मिकम् भौतिकम् आधिदैविकम् इति तापत्रयं भवति। तैः अत्यन्तभयं
दुःखं प्राप्नोमि अहं। पुनः अधिकाः रोगाः कबलिताः भवन्ति मां। रोगयुक्तं मां रोगयुक्तां मां मम परिजनाः त्यजन्ति, किन्तु तेषां व्यसनेन मम भर्ता, मम भार्या, मम सुतः सुता वा परिजनाः, सोदर्यः, पितामात्रा एवं प्रकारेण, मातापिता एवं प्रकारेण मम जनाः मां परित्यक्ताः भवन्ति इति तेषु व्यसनेन अहम् अत्यन्तदुःखितं दुःखम् अनुभवामि। दुःखेन शरीरं कृशमपि भवति। कृशतनुः अहं। पुनः एवमेव न स्मरणमपि न भवति। सर्वविषयान् स्मरामि। दीनः येषु निर्गुण येषु दोषेषु अहं दीनं भवामि। मम मतिः मिथ्याविषयाः ये भवन्ति तेषु एव भ्रमति। पुनः मुह्यति। मां विषयाः मुह्यन्ति। पुनः तेषु वाञ्छाः अपसर्तुं न शक्नोमि। विषयेषु अभिलाषाः, वाञ्छाः, ईप्साः ये भवन्ति तान् अपसर्तुं न प्रभवामि। एवं प्रकारेण सर्वेषु विषयेषु, परिजनेषु, दुःखेषु मम मनः परिभ्रमति। किन्तु एकवारमपि धूर्जटिं त्वां शम्भुं मङ्गलप्रदं न स्मरामि। त्वां स्मर्तुं शून्यमतिः अहं भवामि। अतः हे शिव, हे शम्भो, हे महादेव, मां क्षमस्व। मम सर्व अपराधान् क्षमस्व। श्रीशङ्करकृत शिवापराधक्षमापणस्तोत्रम्। पञ्चमः श्लोकः। स्नात्वा प्रत्यूषकाले स्नपनविधिविधौ नाहृतं गाङ्गतोऽयं पूजार्थं वा कदाचित् बहुतरगहने खण्डबिल्वीदलं वा नानीता पद्ममाला सरसि विकसिता गन्धपुष्पैस्त्वदर्धं क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। हे भगवन्, प्रत्यूषकाले एव उत्थानम् इति शास्त्रेषु वर्तते। प्रभाते एव उत्थानम् इति, उत्थानविधिः इति। तस्मिन् समये नित्यकृत्यं विधाय स्नानं कृत्वा अहं
स्रपनविधिम् अभिषेचनविधिं त्वाम् अभिषेचनं न करोमि। मन्दबुद्ध्या। पुनः तस्मिन् विधौ स्रपनविधौ अभिषेचनविधौ यदि अहम् अभिषेचनं करोमि तस्मिन् समये अहं दीर्घसूत्रत्वात् अलसत्वात् गाङ्गतोयं न आनीय न समर्प्य एव अभिषेचनं करोमि। गाङ्गतोयं गङ्गाजलं भवतः प्रीतिकरं भवति, किन्तु मम अलसत्वकारणात् तं न आनीय न समानीय एव अहं केवलं जलेनैव अभिषेचनं करोमि। कदाचित् एकस्मिन्नपि काले एकस्मिन्नपि दिने अपि तव पूजार्थम् बिल्वदलं न आनीत्वा एव पूजां करोमि। यतोहि बिल्वदलं समानेतुम् अत्यन्त कष्टतरं भवति मम। अतः बिल्वदलं विना एव बिल्वदलं त्वदभीष्टं बिल्वदलं भवति, अत्यन्तप्रीतिकरं भवति, किन्तु तं मम अलसत्वेन एकमपि तं बिल्वदलं न समानीय एव अहं पूजां करोमि। पुनः पद्मानि सरस्येव विकसितानि भवन्ति, न तु मया कल्पितानि, प्रकृत्या एव सम्भवानि भवन्ति। किन्तु तानि पद्मानि नो चेत् पद्ममाला अपि आनेतुं मम क्लेशः, अहं क्लेशम् अनुभवामि। अतः पद्ममाला विना एव पद्मं विना एव अहं त्वां पूजयामि। पुनः सुगन्धपरिमलद्रव्याणि पुष्पाणि विना एव अहं पूजां करोमि मम अलसत्वकारणात्। अतः हे शिव, हे महादेव, हे शम्भो, मम अपराधः क्षमस्व। श्रीशङ्करकृत शिवापराधक्षमापणस्तोत्रं षष्ठः श्लोकः। दुग्धैर्मध्वाज्ययुक्तैर्दधिगुडसहितैः स्नापितं नैव लिङ्गम् नोलिप्तं चन्दनाद्यैः कनकविरचितैः पूजितं न प्रसूनैः धूपैर्कर्पूरदीपैर्विविधरसयुतैः नैव भक्ष्योपहारैः क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। हे भगवन्,
दुग्धैः क्षीरैः क्षीरेण मधुना आज्येन अर्थात् घृतेन दध्ना गुडेन अपि अहं कदाचिदपि न स्नपयामि। भवन्तं त्वां तव लिङ्गं न स्नपयामि। पुनः परिमलभरितैः चन्दनैः मया लेपनं न कृतम्। प्रसूनैः अर्थात् पुष्पैः प्रकृत्या सिद्धैः पुष्पैः अपि पुष्पैः न पूजयामि। कनकविरचितैः पुष्पैः पूजां करोमि इति चिन्तनं किमुत। धूपैः कर्पूरभरित कर्पूरयुक्तदीपैः विविधरसयुतैः नवरसभरितैः भक्ष्यैः उपहारैः अपि भवान् न पूजितः। धूपैः दीपैः कर्पूरादि उपचारैः अहं त्वां न सेवितवान् अथवा सेवितवती। न पूजयामि, न सेवयामि। नानाविध भक्ष्यान् उपहारान् नवरसभरितान् स्वादिष्टपदार्थानि त्वां न निवेदयामि। अतः भो महादेव शम्भो शिव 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 मम अपराधः क्षमस्व, अपराधं क्षमस्व। अत्र प्रतिश्लोके अपि शिव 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 इति त्रिवारं उद्घाटितम्। अर्थात् अधुना अहम् अपराधेन युक्तः, अहम् अत्यधिकं चिन्तां प्राप्नोमि। अतः तया चिन्तया एकवारं न त्रिवारं शिव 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 इति उच्चारणेन मम अपराधः अपगतः भविष्यति इति अत्र अर्थः भवति।